तस्माच्च जायन्ते येषु भयादद कावो अजन्तिरे तस्माच्चाजायावे यत्पुरुषं व्यददु कदिय व्यकल्पयन् मुगं कमश्य कौबाहु कावुरु बाधावुष्यजे ब्राह्मणोश्चमगमाशि बाहु राजन्यकृत उरु तदश्चैश्च भक्त्या पंशुत अजायद तन्दमा मनसो जाद साक्षो सूर्यो अजायद तिन्दे साग्निश्च प्राणात् बायुर्जायद नाभ्य आशिदन्तरिक्षं क्षीर्णो समवत्तदा भक्त्या भूमित्यशोत्तोत्तात् तादगम् अहल्पयन् एता अमिदं पुरुषमान्तम् आदित्यवदन्तमस्तु भारे शब्दानि रूपाणि विचित्यतीर नामानि